श्रीवेङ्कटेश्वर वज्रकवचम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः। आकाशरात् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमः पायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेस्माकं कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। इति मार्कण्डेयकृतश्रीवेङ्कटेश्वरवज्रकवचस्तोत्रं सम्पूर्णम्।